नन्दिनी, भो नन्दिनी, किमर्थं तावद् उच्चैः आह्वयति? पश्यतु, किमपि आनीतवान् अस्मि। किम् आनीतवान्? भवती एव पश्यतु। अहो, मुद्गधान्यम्, गुडः, एलापि अस्ति। एतत् सर्वं कथम् आनीतवान्? बहुकालात् आवयोः एका इच्छा आसीत् किल, पायसं कृत्वा खादनीयम् इति। अतः एव अद्य बहु परिश्रमेण 15 रूप्यकाणि सङ्गृह्य एतत् सर्वम् आनीतवान्। इदानीं भवती समीचीनं पायसं करोतु, आनन्देन खादावः। अस्तु, अहं पाकस्य आरम्भं करोमि। करोतु। पायसं सज्जं भोः। अत्रैव आनयतु, अत्रैव उपविश्य सम्यक् स्वीकुर्वः। पायसं बहु उष्णमस्ति। एलायाः सुगन्धः कथमस्ति? बहु रुचिकरमस्ति इति मन्ये। कोऽपि आगतवान् इति मन्ये। किं कुर्मः इदानीम्? पायसं चषकद्वयपरिमितमेव अभवत्। अत्रापि तस्मै भागः दातव्यः भवति। भवानेव द्वारं न कीलितवान् एव। भोः महाशय, आगतवानेव, किं कुर्मः इदानीम्? भोः दुष्टे, मूर्खे। मां मूर्ख इति वदति वा? भवानेव दुष्ट। न केवलं दुष्ट, भवती शाकिनी, डाकिनी, राक्षसी। मां राक्षसी इति वदति वा? भवान् परममूर्खः। पतिं मां परममूर्खं वदति वा? यदि एवमेव वदति, पश्यतु किं करोमि इति। किं करोति भोः? किं करोमि वा? सम्यक् ताडयामि। ताडयतु यदि धैर्यमस्ति। किमर्थं न ताडयामि? ताडयामि एव, पश्यतु। भगवान्, एषा दुष्टा माम् अद्य मारयति। अहो, असमये अस्थाने आगतं मया, अहं गच्छामि। अहो, कथमपि अतिथिः गतवान्। कथमस्ति मम उपायः? अहं सम्यक् ताडितवान् इव अभिनयं कृतवान्। अहं किं न्यूना वा? अहमपि रोदनं कृतवती इव अभिनयं कृतवती। भवान् ताडितवान् इव अभिनयं कृतवान्, भवती रोदनं कृतवती इव अभिनयं कृतवती, अहम् अपि धावितवान् इव अभिनयं कृतवान्, अहम् अत्रैव अस्मि।